नमो नमः आचार्य। हा, नमो नमः। अद्य मया सह कार्तिक् महोदयः अस्ति। सः इदानीमेव प्रारम्भकक्षां समापितवान्। सः सम्यक् संस्कृतेन वदति। सः वदति फ्लुयेन्सि इतोपि नास्ति इति, परन्तु अहं यथा दृष्टवती सः सम्यक् संस्कृतेन वदति। इदानीं तेन सह संस्कृतेन वार्तालापं करोमि। कार्तिक् महोदय, कृपया भवतः स्वपरिचयं करोतु। अवश्य। अहं अमेरिकादेशे अट्लाण्टा नगरे वसामि। अत्र अहं क्लाउडफ्लेयर इति संस्थायां तन्त्रांश अभियन्ता अस्मि। 14 वर्षाणि पूर्वम् अहम् अमेरिकादेशं उच्चशिक्षां प्राप्तुम् अत्र आगतवान्। शिक्षां प्राप्य अहं तन्त्रांशकार्यं कर्तुम् अट्लाण्टा नगरे आगतवान्। ततः परम् अत्र एव निवसामि। उत्तमम्। कथं संस्कृतभाषायाम् आसक्तिः आगता भवते? बाल्यकालात् एव मम रुचिः पौराणिककथासु सर्वदा आसीत्। अस्माकं पूर्वतनमठाधीशः जगद्गुरु चन्द्रशेखर सरस्वती स्वामी परमाचार्य इति अपि प्रसिद्धः वदितवान्, सर्वे नित्यकर्मणः अनुष्ठानम् अवश्यं कुर्युः इति, तदनन्तरं वेदानाम् अध्ययनम् अपि कुर्युः इति। यदि एतस्मिन् मार्गे अहं गमिष्यामि वा तर्हि संस्कृतभाषायाम् अनिवार्य इति मन्ये। तर्हि परमाचार्याः भवतः प्रेरणां कृतवन्तः। प्रतिदिनम् अहं सन्ध्यावन्दनम् अपि करोमि। तो ज्योतिषशास्त्र अपि रुचिः अस्ति। सर्वे मार्गे संस्कृत भाषा एव अस्ति। सत्यं। किमपि शास्त्रं पठितुम् इच्छति चेदपि संस्कृतभाषा आवश्यकी एव। आम्। किमर्थं संस्कृतं शिक्षणीयमिति निश्चितवान्? आसक्तिः आसीत्, परन्तु कदा तत् शिक्षणीयम् इति निश्चयं कृतवान्? मम एकः प्रियं मित्रम् अस्ति। स अत्र अमेरिकादेशे विश्वविद्यालये तन्त्रांशाचार्य अस्ति। तस्य मम च समानाः रुचयः सन्ति। गतवर्षे सः मां वदितवान्, आवां संस्कृतं पठित्वा भाषायाम् एव वार्तालापं करवावः इति। तदा आसक्ति आगतवान्। तत्समयम् अहं संस्कृतं पठितुं निश्चयं कृतवान्। बहु सम्यक्। एवं समान रुचियुतः जनाः मिलन्ति चेत् बहु सम्यक् प्रेरणा भवति। आम्, सत्यम्। परन्तु तस्य वो विश्वविद्यालय आचार्य अस्ति, तस्य प्रातः कक्षाः सन्ति। तस्य एतस्मिन् वर्गे वो स न आगतवान्। तस्य कक्षायाः समयः अनुकूलः न आसीत्। परन्तु सः संस्कृतं पूर्वमेव जानाति वा? न इदानीं वदितुं च पठितुं न जानाति। ओ, अस्तु अस्तु।
भवान् तं पाठयितुं शक्नोति, तदा भवतः अपि ज्ञानवर्धनं भवति। आम्। इदानीं संस्कृतं शिक्षित्वा किमपि प्रयोजनम् अभवत् वा? बहु प्रयोजनं मन्ये। अहं संस्कृतं यदि अवगन्तुं वक्तुं च शक्नोमि, एतत् ग्रन्थानाम् अध्ययने साहाय्यं भवति। यदि अहं वदामि, बाल्यकाले अहं महाभारतस्य रामायणस्य च कथा पठामि स्म, परन्तु सर्वाः कथाः केवलम् आङ्ग्लभाषायाम् एव पठितवान्। तस्य तेषां ग्रन्थानां अनुवादः समीचीनाः न सन्ति। अनुवादात् परम् अर्थं किञ्चित् परिवर्तते। अतः अहं चिन्तयामि यत् भाषां पठित्वा अवगन्तुम् अनिवार्यम् अस्ति इति। सत्यम्। एकैकः अनुवादः एकैकरीत्या भवति। स्वयं पठामः चेत् साक्षात् ततः वयमेव अवगन्तुं शक्नुमः। समीचीनः विषयः। मम कक्षायाः विषये भवान् कथं ज्ञातवान्? मम मित्रः अस्ति, वदतु। सः उक्तवान् वा? स अवदत् एका उत्तमा संस्कृतशिक्षिका अस्ति इति। तस्याः मातृभाषा एव संस्कृतम् अस्ति। यदा अहं पाठ्यक्रमम् अपश्यं तदा अहम् अचिन्तयं यत् संस्कृतं शिक्षितुं, संस्कृते वाक्यानि रचितुं च सुकरं भविष्यति इति। बहु सम्यक्। भवतः मित्रम् उक्तवान्, परन्तु सः आगन्तुं न शक्तवान् कक्षाम्। अस्तु। प्रारम्भकक्षायाः अनुभवः कथम् आसीत्? भवत्या संस्कृतकक्षा बहु उत्तमा अस्ति। पाठ्यक्रमस्य रचना, प्रतिविषयस्य प्रस्तावः च मह्यम् आनन्दं दत्तवान्। विद्यालये अहं केवलं विभक्तीनां कण्ठस्थीकरणम् एव कृतवान्। भवतः कक्षायां तु क्रमिकः विकासः अभवत्। कण्ठस्थीकरणाय कोऽपि प्रयासः न अभवत्। पठनं, लेखनं, भाषणं च सरलम् इति अनुभूयते। सत्यं। केवलं कण्ठस्थी कुर्मः चेत् कठिनम् इति भासते, परन्तु विभक्तीनाम् उपयोगः कदा कथं करणीयम् इति जानीमः चेत् तदा सुलभतया। कक्षां समाप्य संस्कृतभाषायाः ज्ञानं कथम् अस्ति इदानीं भवतः? वाक्यानि रचयितुं शक्नोति वा, अथवा कोऽपि संस्कृतेन वदति चेत् अवगन्तुं शक्नोति वा? सरलश्लोकानि अवगन्तुं शक्नोति वा? कथम् अस्ति भवतः भाषाकौशलम् इदानीं? सर्वाः पठनं, लेखनं, भाषणं च अवगच्छामि इति। श्लोकानाम् अर्थं ज्ञातुं शक्नोति वा? उदाहरणं, सरलस्य श्लोकाः, एकदन्तं महाकायं तप्तकाञ्चन सन्निभं। श्लोकानां विभक्तीनां इदानीम् अवगच्छामि। तेषाम् अर्थानाम् अपि अवगच्छामि। उत्तमम्। इदानीं कोऽपि संस्कृतेन भाषणं करोति, तदा शृणोति चेत् भवान् अवगन्तुं शक्नोति वा?
आम् अवगच्छामि, हम्म, परन्तु यदि अहं वदामि समयं इति अनुभूयते। समयं किञ्चित् स्वीकरोति चिन्तयित्वा वक्तुं। तथा एव आरम्भे तथा एव भवति, चिन्ता मास्तु। बहवः एतत् शिक्षितुम् आरभन्ते, परन्तु समापयितुं न शक्नुवन्ति। भवान् अपि अन्ते आगन्तुं न शक्तवान्, परन्तु अभ्यासं कृतवान् वा, पाठान् दृष्टवान् वा? पाठान् दृष्टवान्, अभ्यासं निरन्तरं करोमि। अस्मिन् काले नूतनविषयाणाम् अध्ययनं कठिनं भवति। अहमपि कार्याधिकायात् कतिचित् सप्ताहान् पठितुं न शक्नोमि। यदि कार्ये व्यस्तता भवति तर्हि अहं तत् कार्यं प्रथमं करोमि, ततः परं संस्कृतभाषायाः अभ्यासं करोमि। अहं मन्ये यदि दृढनिश्चयः अस्ति तर्हि वयं वर्गे अग्रे गच्छामः इति। भवती भवत्याः कथानुसारं यथा शशककूर्मयोः कथायाम् अस्ति, कूर्मः मन्दं चलति परन्तु निरन्तरं चलति। वयमपि निरन्तरम् अभ्यासं करवाम। समीचीनः विषयः। आम्। कक्षायां भवान् सम्यक् एव वदति स्म। अहं स्मरामि तत् आपणस्य सम्भाषणं। कोऽपि आपणकारः आसीत्, भवान् ग्राहकः भूत्वा गतवान्। तदा अहं स्मरामि बहु सम्यक् वार्तालापं कृतवान्। तत्र तु पूर्वसिद्धतां किमपि न कृतवान्, पूर्वसिद्धतां कामपि न कृतवान्। तत्क्षणे एव वाक्यानि रचित्वा उक्तवान्, सम्यक् एव उक्तवान् आसीत्। तस्यां कक्षायां अहं स्मरामि, सः बहु अधिक मूलं शाकाः विक्रीणाति इति। आम् आम्, सम्यक् आसीत् सम्भाषणं तत् समये। अन्ते अन्यत् किमपि भवान् वक्तुम् इच्छति वा? यदि संस्कृतभाषायाः पठितुम् अवसर सौभाग्यम् इति मन्ये, एवम् अहं भवत्याः शिष्यः अभवम्, इदमपि मम सौभाग्यं मन्ये। मह्यं भवतः आशीर्वादाः आवश्यकाः सन्ति। निश्चयेन ममापि सौभाग्यम्। उत्तम भवत्सदृशाः उत्तम छात्राः लभ्यन्ते चेत् अहं तत् मम सौभाग्यम् इत्येव चिन्तयामि। बहु धन्यवादः कार्तिक महोदय, बहु सम्यक् आसीत्। भवतः संस्कृतवाक्यानि कक्षायामपि बहु सम्यक्। इदानीमपि भवान् समयं स्वीकृत्य अत्र छात्रालापम् आगतवान्, तदर्थम् अहं बहु कृतज्ञा अस्मि। यथा भवान् उक्तवान्, बहु सम्यक् उक्तवान्, शशः कूर्मः तस्याः कथायाः नीतिं। कूर्मः मन्दं चलति परन्तु निरन्तरं चलति, अन्ते सः एव विजयं प्राप्नोति। तथा भवान् अपि निरन्तरं संस्कृत अध्ययनं करोतु। अन्येपि कार्तिक महोदयात् प्रेरणां स्वीकृत्य शीघ्रं नो चेदपि मन्दं चेदपि निरन्तरं संस्कृताध्ययनं कुर्वन्तु इति अहं वदामि। अत्र वयं छात्रालापं समापयामः। धन्यवादः।